एतस्य नमः ओम मण्डलवन्ती अरवाट् सर्वस्य पुनः हिते सकल एतस्य देहिमे एतस्य भूमस्तु एतस्य चन्दन गोटी मारा गोटी मारा नमः एतस्मै सर्वस्य महाविप्र अपना सर्वदेवाना नमः पूजाया प्रतिगच्छन्ति नमः सर्व विनस्तुत पुनयन्ते शान्तिरेव एतस्य नमः गन्धपुष्पाभ्यो नमः नमः आत्रे भारती गङ्गा यमुनाञ्च सरस्वती श्वेत इन्दुके पुण्य भगवतीश्च पाताले एतस्य गन्धपुष्प नमः सर्व विनस्तुतिभ्यो नमः एतस्य पुनयन्ते शान्तिरेव एतस्य सर्वे विष्णुभ्यो नमः।